यो ब्रह्मा ब्रह्मणभुज्जहार प्राणैः स्थिरकृत्तिवासा पिनाकी ईशानो देवः स न आयुर्दधातु तस्मै जुहोमि हविषा घृतेन विभ्राजमानः शरीरस्य मध्याद्रोचमानो घर्मरुचिर्य आगात् समृत्युपासानपनुद्यघोरानिहायुषेणो घृतमत्तु देवः ब्रह्मज्योतिर्ब्रह्मपत्नीषु गर्भय्यमादधात् पुरुरूपं जयन्तम् सुवर्णरम्भग्रहमर्क्यमर्च्यन्तमायुषे वर्धयामो घृतेन श्रियं लक्ष्मीमौबलामम्बिकाङ्गान् षष्ठीं च यामिन्द्रसेनेत्युदाहुः तां विद्यां ब्रह्मयोनिगुं सरूपामिहायुषे तर्पयामो घृतेन दाक्षायण्यः सर्वयोन्यः स योन्यः सहस्रशो विश्वरूपा विरूपा ससूनवः सपतयः स योद्या आयुषेणो घृतमिदं जुषन्ता दिव्या गणा बहुरूपा पुराणा आयुश्चिदो न प्रमद्नन्तु वीरान् तेभ्यो जुहोमि बहुधा घृतेन मानप्रजागुं रीरिषोमोत वीरान् एकः पुरस्तात्य इदं बभूव यतो बभूव भुवनस्य गोपाः यमप्येति भुवनगुं सां पराये स नो हविर्घृतमिहायुषेत्तु देवः वसून् रुद्रानादित्यान् मरुतो दशाध्यान् ऋभून् यक्षान् गन्धर्वागुश्च पितृगुश्च विश्वान् भृगून् सर्पागुश्चाङ्गिरसोद सर्वान् घृतगुं हुत्वा स्वायुष्यामहयामशश्वतु विष्णो त्वन्नो अन्तमश्चर्म यच्च सहन्त्या प्रते दारा मधुश्च्युतवुस्सन्दुह्रते अक्षितम् ॐ शान्तिः शान्तिः शान्तिः।